ॐ गङ्गणपतये नमः श्रीगणेशस्तुति नमस्ते वक्रतुण्डाय त्रिनेत्रं ददते नमः चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बदर नमस्तुभ्यं नाभिशेषाय ते नमः महतेर्चैकदन्ताय शूर्पकर्णाय ते नमः सिन्दुरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः सिद्धिबुद्धियुतायैव विभूतिसहिताय चिन्तामणिधरायैव तथा चिन्तामणे नमः अव्यक्ताय परेशाय परेषां च विहिनाय विघ्नेशाय नमो नमः नानामायाधरायैव मायिनां मोहकारिणे हैरम्बाय नमस्तौभ्यं ब्रह्मणां पतये नमः दर्शय स्वनिजं रूपं भक्तेभ्या प्रीतिदायकं स वयं तेन सर्वनाथाय ते नमः तु तान्तु पुरप्रादूरसि देवो गजानना तं दृष्ट्वा द्वन्द्वत् सर्वे प्रणताभक्तिभावता तानुत्थाप्य स्वयं चेदमब्रवीत् स्तोत्रेण भावितो देवा प्रीतो गुनात्र संशयः य पठे स्तोत्रमेतद्वै स मान्यो भवेत् सुरा वाञ्छितं पुरयिष्याम्यं ते मे सायुज्यमाप्नुयात्